नलो नीलो नभातुं चत्वारि वाक्पदानि गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तोऽस्मित्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणाधिं पूर्वमुच्चार्य व्रणाधिं तदनन्तरं स्वारप्रतरार्धमेतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपमनुस्वारश्चान्त्यरूपं बिन्दरुत्तररूपं नादस्सन्दानं सहि संविता सन्धि सैषा गणेश विद्या गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अर्धं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तोलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्त्याङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायेद्यो नित्यं सुयोगी योगिनां वरः। नमो व्रातपतये नमो गणपते नमः प्रमथपते नमस्ते अस्तु लम्बोदराय कदन्ताय विघ्ननाशिने श्वसूताय श्रीवरदमूर्तये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् औपश्चात्तादौ पुरस्तादौ उत्तरात्तादौ दक्षिणात्तादौ चोर्ध्वात्तादवाधरात्ताद सर्वत्वं मां पाहि पाहि समन्दात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयैलयमीषति सर्वं जगदिदं त्वयि प्रत्ययति त्वं भूमिरापो नलो नीलो नभः चत्वारि वाक्पदानि गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तोऽस्मि त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मो भूर्भुवस्त्वं गणाधिं पूर्वमुच्चार्य व्रणाधिं तदनन्तरं स्वारप्रतरः अर्धेन्दुलसितं तारेण तत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपं स्वारश्चान्त्यरूपं बिन्दरुत्तररूपं नादसन्धानं संविदा सन्धि सैषा गणेश विद्यागणकर्षणगायत्रीदेवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं जगदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तगन्धानुलिप्त्याङ्गं रक्तवाससं ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानम् औपश्चात्तादौ पुरस्तादौ उत्तरात्तादौ दक्षिणात्तादौ अवचोर्ध्वात्तादवाधरात्ताद सर्वत्वं मां पाहि पाहि समन्दात् त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तोऽस्मि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं